अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ पूर्वं प्रवाहि वार्ताः। भारतस्य प्रथमं सौराभियानम् आदित्य L1 इत्येतद् अद्य प्रक्षेपणार्थं सज्जम्। अद्य प्रातः 10:12 वादने आन्ध्रप्रदेशस्य श्रीहरिकोटा स्थितात् अन्तरिक्षकेन्द्रात् प्रक्षेपयिष्यते। सूर्येण सम्बद्धानां समेषां गतिविधीनां करिष्यति अध्ययनम्। दिल्ल्याम् आयोजयिष्यमाणाय G20 शिखर सम्मेलनाय सज्जताः अन्तिमचरणे। सुरक्षायाः सुदृढाः प्रकल्पाः समाचरिताः। दिल्ल्यारक्षिबलेन करिष्यते अद्य पूर्वाभ्यासः। यातायातेषु प्रतिबन्धः प्रवर्तयिष्यते। राजस्थाने शासन परिवर्तनाय भाजपादलस्य परिवर्तनयात्रा अद्य आरभते। भाजपादलस्य अध्यक्षः JP नड्डाः करिष्यति यात्रायाः शुभारम्भम्। 18 दिनेषु 68 जनसभाः आयोजयिष्यन्ते। भारतीयमूलस्य थर्मन् षणमुगरत्नम् इत्येषः सिङ्गापुरे राष्ट्रपतित्वेन चितः जातः। प्रतिद्वन्द्विनं भूरि अङ्कान्तरालेन पराजितवान्। 70.4% अर्जितवान् मतदानम्। एशिया चषक प्रतियोगितायाम् अद्य भारत पाकिस्तान मध्ये भवेत् स्पर्धा। श्रीलङ्कायां कैंडी पल्लीकेले अन्ताराष्ट्रिय क्रीडाङ्गणे खेलिष्यति दलद्वयम्। जयेन समं स्पर्धारम्भार्थं भविष्यति भारतस्य प्रयासः। भारतस्य प्रथमं सौराभियानम् आदित्य L1 इत्येतत् अद्य प्रक्षेपणार्थं सज्जमस्ति। एतत् हि अद्य प्रातः 10:12 वादने आन्ध्रप्रदेशस्य श्रीहरिकोटा स्थितात् अन्तरिक्षकेन्द्रात् प्रक्षेपयिष्यते। भारतीयान्तरिक्षानुसन्धान संघटनस्य प्रमुखः S सोमनाथः आदित्य L1 इत्याख्यस्य उपग्रहस्य प्रक्षेपणात् प्राक् तिरुपति स्थिते चेंगल्ल परमेश्वरी मन्दिरे पूजाम् अनुष्ठितवान्। सः अभियानस्य सफलताम् आलक्ष्य वैज्ञानिकानां भूरिश्रमे च विश्वासं व्यक्तवान्। अवधेयं यत् चातुर्मासिकम् आदित्य L1 इति एतत् अभियानं 15 लाख किलोमीटर मितं दौर्यं सम्पूरयिष्यति। आदित्य L1 इति सूर्यस्य पृष्ठे कोरोनल तापमानं, कोरोनल द्रव्यमानोत्सर्जनं, पूर्ववर्ति ज्वालनम् अथ साकल्येन ज्वालन प्रक्रियाः च अवगन्तुं प्रयतिष्यते। सूर्ये घटमानानां प्रचण्ड सौरोत्पातानाम् अपि अध्ययनम् एतस्य उद्देश्यं भविष्यति। आदित्य L1 इति सूर्यस्य अध्ययनं कर्तुं प्रथमा अन्तरिक्षाधारिता प्रयोगशाला अपि सम्भविष्यति। एतत् सकलमपि सौराभियानं सर्वथा स्वदेशसम्बद्धमस्ति इति ध्यातव्यम्। राष्ट्रिय राजधान्यां दिल्ल्यां G20 समूह शिखर सम्मेलनम् उद्दिश्य सज्जताः अन्तिमचरणे सन्ति। अन्तिमचरणात्मिकीं सज्जतां निरीक्षितुम् अद्य श्वः च दिल्ल्यां विशिष्टातिथीनां यानानां सुरक्षा पुरस्सरं सुचारुतया च गमनागमनं सुनिश्चेतुं पूर्वाभ्यासः करिष्यते। अत्रान्तरे दिल्ल्यां स्थिताः अनेके मार्गाः परिवर्तयिष्यन्ते। अत्र सन्दर्भे यातायातारक्षिबलेन परामर्शः प्रकाशितः अस्ति यत् दिनद्वयं यावत् अधिकाधिकं जनाः मेट्रो रेल यानस्य प्रयोगं कुर्वन्तु येन असुविधा न भवेत्। पूर्वाभ्यासस्य समयः अद्य प्रातः 8:30 वादनात् मध्याह्नं 12 वादनं यावत् नियतः अस्ति। तथैव सायं 4:30 वादनात् सायं 6 वादनं यावत् अथ सायं 7 वादनात् रात्रौ 11 वादनं यावत् पुनरेकवारम् अभ्यासः करिष्यते। राजस्थाने शासन परिवर्तनाय भारतीय जनता पार्टी दलस्य परिवर्तनयात्रा अद्य प्रभृति आरप्स्यते। प्रथम परिवर्तनयात्रां भारतीय जनता पार्टी दलस्य राष्ट्रीय अध्यक्षः JP नड्डाः सवाई माधोपुरस्य त्रिनेत्र गणेश मन्दिरतः हरितध्वजं प्रदर्श्य समारप्स्यते। JP नड्डाः यात्रायामपि भागं ग्रहीष्यति। यात्रायाः शुभारम्भात् प्राक् नड्डाः त्रिनेत्र गणेश मन्दिरे पूजामपि करिष्यति। मन्त्रोच्चारपूर्वकं यात्रायाः शुभारम्भः भविष्यति। अवधेयं यत् 18 दिनात्मिकी एषा परिवर्तनयात्रा 4 दिक्षु पृथक् पृथक् दिनाङ्केषु समारप्स्यते। अथ 47 विधानसभा क्षेत्रेभ्यः एषा परिवर्तनयात्रा प्रवर्तयिष्यते।
अत्रान्तरे 68 जनसभाः आयोजयिष्यन्ते। सितम्बर मासस्य 19 दिनाङ्के एषा यात्रा जयपुरं प्राप्स्यति, यत्र विशालजनसभायाः आयोजनं विधास्यते। सिंगापुरदेशतः पुनरेकवारं भारतवंशी राष्ट्रपतिं प्राप्तवान्। भारतीयमूलस्य पूर्वमन्त्री थर्मन् षणमुगारत्नम् इत्येषः सिंगापुरे राष्ट्रपतिपदाय आचरिते निर्वाचने स्वीयप्रतिद्वन्द्विनं पराजित्य विजयं प्राप्तवान्। सः 70.4% मतदानं समर्ज्य सिंगापुरस्य नवमः राष्ट्रपतिः भविष्यति। थर्मन् षणमुगारत्नम् इत्येषः वर्तमानराष्ट्रपतेः हलीमा याकूब इत्येतस्याः स्थानं ग्रहीष्यति। ध्येयं यत् हलीमायाः पिता भारतीयमूलस्य आसीत्, तदीया माता च मलयमूलस्य आसीत्। असम राइफल्स् इत्यस्य महानिदेशकः लेफ्टिनेंट जनरल पीसी नायरः अवदत् यत् कुसमयः सम्प्राप्तं गतः। हिंसा प्रभावितं मणिपुरम् इदानीं सुसमयं प्रति अग्रेसरति। संचारपटलेषु असम राइफल्स् सम्बद्धान् पक्षपातपरकान् विभिन्नान् आरोपान् खण्डयन् सः सबलं प्रत्यपादयत् यत् असम राइफल्स् निष्पक्षमस्ति, अपि च अनेन मणिपुरे उभयसमुदाययोः जनाः रक्षिताः। I want to clarify here that all the forces, whether it is the Indian Army, Assam Rifles, the other CAPFs who are here, as also Manipur Police, all of them are working under extremely tiring conditions. So when you're operating for such a long period of time, every single day, obviously there are certain misunderstandings that take place, and those are very far and few between, and surely that has not in any way hindered our operations. The only issue is, the media sometimes blows this up to highlight that there is something wrong. It is not the case. Let me assure you that there is absolute good relationship between all the security forces, and there is a security advisor there at whose behest, and we operate on a daily basis, so there is actually no issue. जीडीपी इत्यस्य सकलगृह्योत्पादस्य उत्तमाङ्कानाम् अनन्तरं जीएसटी इत्यस्य वस्तु सेवाकरस्य अपि तादृशाः एव उत्साहजनकाः परिणामाः आगताः। अगस्त मासस्य 59,01,00,000 अधिकम् एव वस्तु सेवाकरराजस्वम् एकत्रीकृतम्। एतत् राजस्वं गतवर्षे एतन्मासे एव सङ्कलितराजस्वस्य तुलनायां 11% अधिकम् अस्ति। प्रवर्तन निदेशालयेन जेट एयरवेज इत्यस्य विमानसमवायस्य संस्थापकः नरेश गोयलः निगृहीतः। तस्य निग्रहणं बैंकीय प्रवञ्चना सम्बद्धे धनशोधन प्रकरणे जातम्। तत्रान्तरे गोयलः शुक्रवासरे प्रवर्तन निदेशालयेन मुम्बय्यां परिपृष्टः। तदनन्तरं सः अधिकारिभिः निगडितः। सूचनानुसारि नरेश गोयलः 38,500 कोटिरूप्यकात्मके कैनरा बैंक प्रवञ्चनाकाण्डे धृतः अस्ति। चीन देशस्य तथा कथितस्य एकस्य मानचित्रस्य अन्ताराष्ट्रियस्तरे महान् विरोधः जायते। भारतेन तत् मानचित्रं पूर्वमेव निरस्तीकृतम् अस्ति। अपरतः वियतनामस्य विदेशमन्त्रालयेन चीनस्य स्वामित्वघोषाधृतं कीदृग्विधम् अपि तथोक्तं मानचित्रं प्रत्याख्यातम्। वियतनामम् अतिरिच्य इंडोनेशिया, मलेशिया, फिलीपीन्स्, ताइवान् देशैः अपि एतस्य चीन पदक्षेपस्य विरोधः कृतः अस्ति। त्रयोविंशत्यधिक-2000तमाब्दीयायाम् एशिया चषक क्रिकेट स्पर्धा मालिकायाम् अद्य भारत पाकिस्तानयोः द्वन्द्वं श्रीलङ्कायाः कैण्डी क्रीडाङ्गणे भविष्यति। एतदर्थं दलद्वयं सुसज्जं दृश्यते। उभे अपि दले एतां स्पर्धां जेतुं सर्वात्मना प्रयतिष्येते।
US ओपन टेनिस स्पर्धा मालिकायाः पुरुषयुगलवर्गे भारतस्य रोहन बोपन्नाः तृतीयं चक्रं प्राविशत्। भारतस्य रोहन बोपन्नाः ऑस्ट्रेलिया देशस्य मैथ्यू एब्डेनेन सह द्वितीये चक्रे रूस कजाकिस्तानयोः रोमन सफी उलिनस्य एंड्री गोलुवेबस्य च युगलं 6-3 इत्येतैः अंकान्तरालैः पराजितवान्। प्रियाः दर्शकाः, भवतां प्रियङ्करः वार्तावली कार्यक्रमः अद्य सायं 6:30 प्रसारयिष्यते। कार्यक्रमस्य पुनः प्रसारणं च भवन्तः श्वः प्रातः 7:30 अवलोकयितुं शक्नुवन्ति। नरो जानाति सारता कः विस्मर्तुं शक्नोति तदैतिहासिकं दिनं यदा चन्द्रयानं साफल्येन चन्द्रधराम् अस्पृशत्। क काला कानि मित्राणि, क देश को व्ययागमो, कश्चाहं का चमे शक्ति रिति चिन्त्यं मुर्मुः। द्विचक्रिका रे द्विचक्रिका, कुत्र गच्छति द्विचक्रिका। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।